ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ ಇದು ಹರ್ಷಣಯೋಗದ ಬುಧವಾರ ಈ ಬುಧವಾರದ ದಿನ ನಾವು ಶ್ರೀ ವಕ್ರತುಂಡ ದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಸಕಲ ವಿಘ್ನಗಳು ನಾಶವಾಗುತ್ತವೆ ಮಹಾಪಾತಕಗಳು ನಾಶವಾಗುತ್ತವೆ ಸಂಕಷ್ಟಗಳು ದೂರವಾಗುತ್ತವೆ ಲಾಭವಾಗುತ್ತದೆ ಮತ್ತು ಅಭೀಷ್ಟ ಫಲಗಳು ಅಂದರೆ ಇಚ್ಛಿತ ಫಲಗಳು ದೊರೆಯುತ್ತವೆ ಈ ಮಂತ್ರವನ್ನು ಕೇಳುವ ಮೊದಲು ಗಣೇಶ ದೇವರಿಗೆ ತೆಂಗಿನಕಾಯಿ ಹಾಗೂ ಕದಳಿ ಫಲ ಅಂದರೆ ಬಾಳೆಹಣ್ಣನ್ನು ಅರ್ಪಿಸಿದರೆ ತುಂಬಾ ಉತ್ತಮ ಮಂತ್ರವನ್ನು ಇವತ್ತು ನೀವೇ ಪಾರಾಯಣ ಮಾಡಿದರೆ ಉತ್ತಮ ಫಲಗಳು ಅತಿ ಶೀಘ್ರದಲ್ಲಿ ದೊರೆಯುತ್ತವೆ ಮಂತ್ರಶ್ರವಣ ಮಾಡಲು ಸಾಧ್ಯವಾಗದಿದ್ದರೆ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಶ್ರವಣ ಮಾಡಿ ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ ಗ್ಯಾಸ್ಟ್ರಿಕ್ ಇಂದ ಎದೆ ಉರಿಯುತ್ತಿದ್ದರೆ ಅರ್ಧ ಲಿಂಬೆ ಹಣ್ಣಿನ ರಸಕ್ಕೆ ಒಂದು ಚಮಚ ಜೇನು ತುಪ್ಪ ಮತ್ತು ಸ್ವಲ್ಪ ಬೆಲ್ಲದ ಪುಡಿಯನ್ನು ಹಾಕಿ ಚೆನ್ನಾಗಿ ಮಿಕ್ಸ್ ಮಾಡಿ ಸೇವಿಸಿ ಹೀಗೆ ಮಾಡುವುದರಿಂದ ಪಿತ್ತದೋಷ ಶಮನಗೊಳ್ಳುತ್ತದೆ ಬಂಧುಗಳೇ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ मन्त्रश्रवणमाड जैवक्रतुण्डदेवा ए कमेण्ट् मा बन्धुगे मन्त्रपारायणवनु शुरुमाडोण विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणाम् प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थं यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यं प्रभुम् सदाभीष्टमहं भजेयम् विज्ञनार्गलानाम् विनिपातनार्थं यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थं यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् सदाभीष्टमहं सदाभीष्टमहम् भजेयम् विनिपातनार्थं विनिपातनार्थम् यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानां विनिपातनार्थं यं नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् बजेयम् विग्नार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहं भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थं यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थं यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थं यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहं भजेयम् विघ्नार्गलानां विनिपातनार्थं यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थं यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यं प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थं यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थं यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यं प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थं यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थं यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यं प्रभुम् सदाभीष्टमहं भजेयम् विग्नार्गलानाम् विनिपातनार्थं यम् नारिकेळैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थं यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यं प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम्नारिकेलैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थं यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यं प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थं यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थं यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यं प्रभुम् सदाभीष्टमहं भजेयम् विज्ञनार्गलानाम् विनिपातनार्थं यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थं यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थं यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थं यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यं प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थं यम् नारिकेळैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुं सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुं सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुं सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थं यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थं यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यं प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थम् यम् नारिकेलैहि कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानां विनिपातनार्थं यं नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानां विनिपातनार्थं यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थं यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेलैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थं यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यं प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थं यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् बजेयम् विग्नार्गलानाम् विनिपातनार्थम् यम्नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम्नारिकेलैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यं प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थं यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यं प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थम् यम्नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थं यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यं प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थं यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थं यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यं प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थं यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विग्नार्गलानाम् विनिपातनार्थम् यम्नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यं प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम्नारिकेळैः कदळीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुम् सदाभीष्टमहम् भजेयम् विज्ञार्गलानाम् विनिपातनार्थम् यम् नारिकेळैः कदलीफलाद्यैः प्रतारयन्ते मदवारणास्यम् प्रभुं सदाभीष्टमहम् भजेयम्